ॐ रौद्रार्हन्ति चणैर्वण्णैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुद्याः तत्र तिङन्ते यङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र आदौ तावत् ऋग्रिकौचलुकी ऋतश्च इति सूत्रद्वयान्तर्गतत्वेन अस्माभिः वृतधातोः नाम ऋदुपधस्य धातोः अवर्वर्तीत् अवरिवर्तीत् अवरीवर्तीत् इत्यादीनि रूपाणि तत्र लुङि दृष्टानि। ततः लृङ्लकारे अपि रूपाणि दृष्टानि। तदनन्तरं ऋतश्च इति सूत्रस्य उदाहरणत्वेन तत्र क्रिय धातुः नाम डुक्रिय इति धातुः अत्र स्वीकृतः। तस्य चर्करीति चर्करति चरि कर्ति इत्यादीनि रूपाणि साधितानि। लुङि अचर्कारीत् इत्युक्तं। ततः उक्तं यत् ऋतश्च इत्यत्र तपरकरणत्वात् कृ विक्षेपे इति योऽयं धातुः तस्मात् तु तस्य तु एते त्रयः आगमाः न भवन्ति इति। अतः तातर्तितातीर्थः तातिरति इत्यादीनि एव अत्र रूपाणि भवन्ति। अत्र मूले प्रदत्तानि रूपाणि पुरस्कृत्य आन्तं सर्वाणि अपि रूपाणि अस्माभिः उक्तानि, सर्वेपि विशेषाः दृष्टाः। ततः ऋगतौ धातुः, ऋरूपः एव धातुः, तस्य केचन विशेषाः अस्माभिः दृष्टाः दृश्यमानाश्च वर्तन्ते। तत्र उक्तं यत् अर्तेः यङ्लुकि द्वित्वे अभ्यासस्य उरदत्वं रपरत्वं रादिशेषः ऋक् ऋग्रीकोस्तु अभ्यासस्यासवर्णे इति इयम् अरर्ति अरियर्ति अररीति अरियरीति ऋकः पक्षे इमानि रूपाणि दृष्टानि। ततः द्विवचने अऋतः अरीऋतः ऋकः ऋकः रीकश्च पक्षे, पूर्वमपि ऋकः ऋकः रीकश्च पक्षे, ऋकः रीकः च पक्षे समानमेव रूपं। बहुवचने तु अदादेशे सति यणि च सति रोरि इति लोपे सति तत्र ढ्रलोपे पूर्वस्य दीर्घणः इत्येतस्य प्रवृत्तौ आरति इति रूपं भवति। तत्र उक्तं ऋकः रोरि इति लोपः न च तस्मिन् कर्तव्ये यणः स्थानिवत्वं पूर्वत्रासिद्धे तन्निषेधात् आरति। ततः ऋकि रीकि च अरीरति इति रूपाणि साधितानि। नाम अयमेव अत्र विशेषः अस्माभिः अवलोक्यमानः वर्तते यत् तत्र नाम ऋकः रीकश्च पक्षे इङादेशकारणात् समानमेव रूपं भवति, रूपे भेदो न भवति इति प्रथमपुरुषस्य
रूपाणि ऋ गतौ इति धातोः अस्माभिः दृष्टानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। रुको रो रीति लोप इति ननु रेफस्य लोपे कर्तव्ये यणादेशसम्पन्नस्य रेफस्य अचः परस्मिन् पूर्वविधौ इति स्थानिवत्वात् ऋकार परकत्वात् रेफपरकत्वाभावात् कथं पूर्वरेफस्य लोप इत्यत आह पूर्वत्रासिद्धे तन्निषेधादिति। पूर्वत्रासिद्धीयकार्ये कर्तव्ये स्थानिवत्वनिषेधादित्यर्थः। आरतीति आरुर् अति इति स्थिते पूर्वरेफस्य लोपे सति ढ्रलोपे पूर्वस्य दीर्घोणः इति दीर्घः न च यणः स्थानिवत्वं शङ्क्यं दीर्घविधौ तन्निषेधादिति भावः। अरीरतीति द्वित्वे उरुदत्वे हलादिशेषे रिकिरीकी च कृते परत्वात् अभ्यासस्य इङि ततो यणि ऋग्रीकोस्तुल्यमेव रूपमित्यर्थः। एतावत् पर्यन्तः भागः व्याख्यायाश्च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तत्र अष्टमः पाठः यङ्लुक् प्रकरणस्य प्रवृत्तोऽभूत्। अधुना तावत् अस्माकं क्रमे यङ्लुक् प्रकरणस्य अस्य तत्र नवमः पाठः आरब्धो भवति। तत्र यद्यपि मूले लिङ्गः रूपाणां विषये अग्रे चर्चा क्रियमाणा अस्ति, परन्तु वयं तत्र क्रमशः रूपाणि वदामः। एतावता अस्माभिः लट्लकारस्य प्रथमपुरुषस्य एकवचनरूपाणि एव उक्तानि सन्ति, अन्यानि रूपाणि अपि वदामः। नैव, प्रथमपुरुषस्य सर्वाणि एकवचने अपि द्विवचने अपि बहुवचने अपि। मध्यमपुरुषस्य रूपाणि वक्तव्यानि सन्ति। तत्र कथयति व्याख्याता अरर्षि इति ऋकः पक्षे, अर्यर्षि इति ऋकः रीकश्च पक्षे। सर्वे विचाराः तथैव यथा प्रथमपुरुषस्य एकवचने कृताः इति ईडभावपक्षे उच्यमानानि सन्ति रूपाणि। ईटः पक्षे कथयति अररीषि, ईडभावे कथयति अर्यरीषि। नाम ईटः पक्षे तत्र अररीषि इति खलु उच्यमानं वर्तते। ईटः पक्षे अपि च ऋकः पक्षे इदं रूपं भवति अररीषि इति। धातोः गुणादिकं सर्वं द्रष्टव्यं। ततः अर्यरीषि ईटः पक्षे ऋकः रीकश्च पक्षे इदं रूपं भवति इत्यर्थः। सम्यक्। मध्यमपुरुषस्य द्विवचने रूपद्वयं कथयति। तत्र ऋकः पक्षे अरृथः, ऋकः रीकश्च पक्षे इयङादेशे सति अरीरुथः। बहुवचने अपि विसर्गश्रवणं न भविष्यति तावदेव। तत्र अरृथा अरीरुथा इति बहुवचने रूपाणि ज्ञातव्यानि। उत्तमपुरुषस्य एकवचने कथयति, ऋकः पक्षे कथयति, ऋकः ईडभावपक्षे च कथयति अरर्मि। ऋकः रीकश्च पक्षे, परन्तु ईडभावे एव अरीयर्मि। इदानीं ऋकः पक्षे कथयति ईटि सति अररीमि, ऋकः रीकी च कथयति अरियरीमि। सम्यक् इति उत्तमपुरुषस्य एकवचने इमानि रूपाणि भवन्ति, 4 रूपाणि। ततः
द्विवचने नाम उत्तमपुरुषस्य द्विवचने कथयति। अर्रुवः गुणः न भविष्यति। रिकः रीकश्च पक्षे इयङादेशे सति अरीरुवः बहुवचने न दत्तमस्ति, परन्तु सरलमेव मस् प्रत्ययः भवति तावदेव। अर्मः बहुवचने अरीरुमः इति। समीचीनम्। इदानीम् अग्रे तत्र लिटि, तत्रापि क्रीलिटि, तत्रापि रुकः पक्षे रूपं कथयति। अरराञ्चकार। रूपाणि वदामः। अरराञ्चकार, अरराञ्चकृतुः, अरराञ्चक्रुः, अरराञ्चकर्थ, अरराञ्चकृतुः, अरराञ्चक्र, अरराञ्चकार, अरराञ्चकर, अरराञ्चकृप, अरराञ्चकृम। सम्यक्। भुवि लिटि अपि कथयामः। अररां बभूव, अररां बभूवतुः, अररां बभूवुः, अररां बभूविथ, अररां बभूवथुः, अररां बभूव, अररां बभूव, अररां बभूविव, अररां बभूविम। सम्यक्। ततः असिलिटि। अररामास, अररामासतुः, अररामासुः, अररामासिथ, अररामासथुः, अररामास, अररामास, अररामासिव, अररामासिम। सम्यक्। ततः क्रीलिटि। ततः रिकः रीकश्च पक्षे रूपाणि वदामः। तत्र इयङादेशे सति रूपसाम्यमेव भवति। आदौ क्रीलिटि तत्र वदामः। अरियराञ्चकार, अरियराञ्चकृतुः, अरियराञ्चक्रुः, अरियराञ्चकर्थ, अरियराञ्चकृतुः, अरियराञ्चक्र, अरियराञ्चकार, अरियराञ्चकर, अरियराञ्चकृव, अरियराञ्चकृम। भुविलिटि। अरियरां बभूव, अरियरां बभूवतुः, अरियरां बभूवुः, अरियरां बभूविथ, अरियरां बभूवथुः, अरियरां बभूव, अरियरां बभूव, अरियरां बभूविव, अरियरां बभूविम। असिलिटि। अरियरामास, अरियरामासतुः, अरियरामासुः, अरियरामासिथ, अरियरामासथुः, अरियरामास, अरियरामास, अरियरामासिव, अरियरामासिम। समीचीनं। ततः लुटि रुकः पक्षे कथयति। अररिता। एवं खलु। तत्र अररिता रुकः पक्षे एव आदौ रूपाणि कथयामः। अररिता, अररितारौ, अररितारः, अररितासि, अररितास्थः, अररितास्थ, अररितास्मि, अररितास्वः, अररितास्मः। रिकः रीकश्च पक्षे इयङादेशकारणात् समानानि एव रूपाणि भवन्ति। अतः कथयति व्याख्याता अरियरिता रूपाणि वदामः। अरियरिता, अरियरितारौ, अरियरितारः, अरियरितासि, अरियरितास्थः, अरियरितास्थ, अरियरितास्मि, अरियरितास्वः, अरियरितास्मः। समीचीनम्। ततः लृट्लकारे रुकः पक्षे कथयति अररिष्यति। अररिष्यति, अररिष्यतः, अररिष्यन्ति, अररिष्यसि, अररिष्यत्थः, अररिष्यथ, अररिष्यामि, अररिष्यावः, अररिष्यामः। ततः अग्रे तत्र रिकः रीकश्च पक्षे इयङादेशद्वारा समानानि एव रूपाणि भवन्ति। अतः कृत्वा एकविधमेव रूपं कथयति। अरियरिष्यति रूपाणि वदामः। अरियरिष्यति, अरियरिष्यतः, अरियरिष्यन्ति, अरियरिष्यसि, अरियरिष्यत्थः, अरियरिष्यथ, अरियरिष्यामि, अरियरिष्यावः, अरियरिष्यामः। समीचीनं। ततः अग्रे लकारः भवति लोट्लकारः। तत्र अरर्तु, अरियर्तु इति कथति। नाम
ईडभावपक्षे इदमुच्यमानं वर्तते। अरर्तु इति रुकः पक्षे, अरियर्तु इति रिकः रीकश्च पक्षे, ईडभावे प्रथमपुरुषस्य एकवचने। ईटः पक्षे अररीतु, अरियरीतु। अररीतु इति ईटः पक्षे रुकि सति, अरियरीतु इति ईटः पक्षे रिकि रीकि च सति इयङादेशः भवति। सम्यक्। तातङः पक्षे अर्तात्, रुकः तातङि रुकि, तदभावे रिकि रीकि च इत्यर्थः। अरीरुतात् इति षोडश रूपाणि प्रथमपुरुषस्य एकवचने अत्र भवन्ति। समीचीनं। द्विवचने कथयति अरृतां, रुकः पक्षे, रिकः रीकश्च पक्षे अरीरुताम्, एवं खलु। बहुवचने रुकः पक्षे आरतु, रिकः रीकश्च पक्षे अरीऋतु, एतावता प्रथमपुरुषः सम्पन्नः। मध्यमपुरुषे रुकि ईडभावे च कथयति अर्हि। अत्र ईटः तु प्रसङ्गः एव न भवति, सत्यम्, एवं खलु। लोटि मध्यमपुरुषे एवमेव। परतः पित्वाभावात्, यतोहि सेर्यपिच्च इति अपित्वं खलु तत्र उच्यते, अतः ञौ इति न प्रवर्तते। अस्तु। रिकः रीकश्च पक्षे इयङादेशे सति समानमेव रूपं कथयति अरियुरुहि। अरि नाम तदेव अरियुरुहि इत्येव रूपं भवति। द्विवचने न दत्तं, परन्तु अस्माभिः ज्ञेयम् अथवा वक्तव्यं। तत्र अरृतं, बहुवचने अरृता, एवं खलु। तत्र इयङ नाम रिकः पक्षे चेत् अरियृतम् अरियृता, एवं रूपाणि इति मध्यमपुरुषः। उत्तमपुरुषे कथयति अरराणि, अरराणि इति रुकः पक्षे, अरियराणि इति रिकः रीकश्च पक्षे इयङादेशे सति। द्विवचने कथयति अरराव इति तत्र रुकः पक्षे, अरियराव इति रुकः रीकश्च पक्षे द्विवचने। बहुवचने अपि तर्हि सरलमेव भवति। अरराम अरियराम इति बहुवचने भवति। सम्यक्। अग्रे लङ्लकारः वर्तते, तत्र कथयति लङि, तत्र यानि रूपाणि व्याख्यात्रा उच्यमानानि सन्ति तत्र कथयति आरः आर्यः आररीत् आर्यरीत्। तर्हि प्रकृते आरः इति यद् रूपं दत्तमस्ति खलु, तत् वस्तुतः रुकि ईडभावपक्षे च रूपमस्ति, एवं खलु। तदेव ऋ धातोः द्वितीये सति अर् ऋ इति खलु अस्माकं सविधे यङ्लुमन्तः धातुः लभ्यते। अजादित्वमस्य अस्ति, अतः आडजादीनाम् इति भवति। वृद्धिः आर् ऋ ईत्, धातोः गुणः आर् अर् ईत्, आररीत्। आर् ऋ त् इति धातोः गुणः आर् अर् त्, हल्ङ्यादिनत्ता लोपः भवति। आर् अर् आरर् इति जायते, तदनन्तरं सस्य ऋत्विसर्गति आरः इति रूपं सिद्धं भवति। समीचीनम्। ततः इति रुकः पक्षे, रिकः रीकश्च पक्षे इङादेशे सति समानमेव रूपं भवति, अतः तत्र कथयति आर्यः, एवं खलु। इति
नैव आरः आर्य सत्यं सत्यम् आर्यः इति कथयति इति ऋकः पक्षे रूपाणि रीकः पक्षे आररीत् इति कथयति तत्र मध्ये ईडा आगत्य तिष्ठति आररीत् इति लभ्यते सम्यक् ऋकः रीकश्च पक्षे कथयति आर्यरीत् समानमेव रूपं भवति द्विवचने कथयति आर्युतां ऋकः पक्षे रीकः पक्षे आर्युर्तां बहुवचने कथयति ऋकः पक्षे आररुः बहुवचने ऋकः रीकश्च पक्षे आर्यरुः पुनः मध्यमपुरुषे तत्र ईडभावे ऋकि च समानानि एव रूपाणि सन्ति समाने एव रूपे स्तः आरः आर्यः इति कथयति ईटः पक्षे तु रूपभेदः अस्ति आररीः आर्यरीः इति कथयति मध्यमपुरुषस्य द्विवचनस्य कथयति आरृतं बहुवचने ऋकः पक्षे द्विवचने ऋकः रीकश्च पक्षे आर्युतं बहुवचने ऋकः पक्षे कथयति आरृता ऋकः रीकश्च पक्षे कथयति आर्युरुता सम्यक् उत्तमपुरुषस्य एकवचने ऋकः पक्षे कथयति आररं ऋकः रीकश्च पक्षे कथयति आर्यरं सम्यक् ततः बहुवचने नैव द्विवचने कथयति आर्व ऋकः पक्षे ऋकः रीकश्च पक्षे आर्युर्व बहुवचने अपि यत्र ज्ञेयानि आर्म आर्यर्म एवं रूपद्वयं बहुवचने अपि उत्तमपुरुषस्य ज्ञातव्यम् इति लङ्लकारः समीचीनम् इदानीमग्रे कथयति विधिलिङि अर्यात् अरीर्यात् नाम विधिलिङि तत्र ऋकः पक्षे अर्यात् ऋकः पक्षे अरीर्यात् पुनः तत्र अर्याताम् इति नाम प्रथमं रूपद्वयं यदस्ति पूर्वम् अधुनैव यत् पठितम् अर्यात् अरीर्यात् एतत् प्रथमपुरुषस्य एकवचने द्विवचने अर्याताम् अरीर्याताम् इति द्विवचने बहुवचने नाम अत्रापि ऋकः पक्षे एकः ऋकः रीकश्च पक्षे अपरः ऋकः रीकश्च पक्षे यथा पूर्वं समानमेव रूपं सर्वत्र दृष्टं तद्वत् अत्रापि इयङादेशकारणात् समानमेव रूपम् बहुवचने अर्युः ऋकः पक्षे ऋकः रीकश्च पक्षे अरीरुः इत्यादीनि रूपाणि भवन्ति एवं खलु तर्हि मध्यमपुरुषे उत्तमपुरुषे चापि वदामः मध्यमपुरुषस्य एकवचने अर्याः अरीर्याः अरीर्याः द्विवचने अर्यातं ऋकः रीकश्च पक्षे अरीर्यातं बहुवचने ऋकः पक्षे अर्याता ऋकः रीकश्च पक्षे अरीर्याता उत्तमपुरुषस्य एकवचने ऋकः पक्षे अर्यां ऋकः रीकश्च पक्षे अरीर्यां द्विवचने ऋकः पक्षे अर्याव ऋकः रीकश्च पक्षे अरीर्याव बहुवचने अर्याम ऋकः पक्षे ऋकः रीकश्च पक्षे अरीर्याम इमानि रूपाणि भवन्ति अग्रे कथयति आशीर्लिङि विशेषमाः लिङि स्तिपेति मूले पश्यामः लिङि स्तिपादि निर्देशात् गुणोऽर्थसंयोगाद्योः इति गुणो न कथयति ऋकि
अर् ऋ यात् इति स्थिते अर्तीति ष्टिपा निर्देशात् गुणोर्तिसंयोगाद्योः इति गुणो नेत्यर्थः रीङ् इति कथयति। ऋकारस्य इति शेषः। तथा च अर् रि यात् इति स्थिते आह दीर्घ इति। ततः पूर्वं रलोपः इत्युक्तं खलु, नाम रोरि इत्यनेन अर् रि यात् इत्यत्र रेफस्य लोपः भवति। ततः ढ्रलोपे पूर्वस्य दीर्घः तदेव कथयति। रोरि इति लोपे ढ्रलोपे पूर्वस्य इति दीर्घः इत्यर्थः। तथा च परिनिष्ठितमाः आर्यात् एवं खलु इति। ऋकः पक्षे आर्यात् इति रूपं भवति। तर्हि आर्यात् आर्यास्ताम् आर्यासुः आर्याः आर्यास्तम् आर्यास्त आर्यासम् आर्यास्व आर्यास्म एवं खलु। अग्रे कथयति ऋग्रीकोस्त्वाः अरिर्यात् उल्लिखितमस्ति खलु। अरिर्यात् तत्र कथयति प्रक्रियां दर्शयति व्याख्यातः सौकर्यार्थं कथयति अरिर् यात् अरिर् यात् इति स्थिते इवर्णस्य इयङ् ऋकारस्य रिङ् लोपो विवरवलिति यलोपस्तु न बहिरङ्गत्वेन रिङः असिद्धत्वात् अचः परस्मिन् पूर्वविधौ स्थानिवत्वाच्च न पदान्त इति निषेधस्तु न शङ्क्यः स्वरदीर्घयलोपेषु लोपरूपाजादेशः एव न स्थानिवत् इत्युक्तेः एतत् सर्वं पूर्वं पठितमस्ति इति भावः। अतः ऋग्रीकोः पक्षे तत्र अरिर्यात् अरिर्यास्ताम् अरिर्यासुः अरिर्याः अरिर्यास्तम् अरिर्यास्त अरिर्यासम् अरिर्यास्व अरिर्यास्म एवम् अत्र रूपाणि ज्ञातव्यानि भवन्ति। सम्यक्। ततः लुङि कश्चन विशेषः अग्रे व्याख्यात्र उच्यमानः वर्तते। मूले तु यद्यपि नास्ति, विशेषः न समानमेव। लुङि आरारीत् इति ऋकः पक्षे रूपाणि भवन्ति। आर्यारीत् इत्यादीनि च ऋकः रीकश्च पक्षे इयङि सति समानानि एव रूपाणि भवन्ति। वयमादौ ऋकः पक्षे रूपाणि वदामः। तत्र प्रक्रियां यदि पश्यामः तर्हि तद् अ ऋ इत्यवस्थायां ऋगागमः भवति। ततः तिपि सति अ ऋ ति आडागमः आ ऋ ति चिलीचिलेः सिच् इडागमः ति इत्येतस्य इकारस्य लोपः। ततः अस्तिजो वृत्तेन ईडागमः अपि अत्र द्रष्टव्यः। आ अर् ऋ इ स् ईत् इति स्थितिः जायते। इति ईट् इत्यनेन सकारलोपः भवति। इ अनयोः सवर्णदीर्घः जायते। ततः वृद्धौ सत्याम् आटश्च इति वृद्धौ सत्यां सिजिवृद्धिः परस्मैपदेषु इति वृद्धौ सत्यां च आरारीत् इति आहत्य रूपं लभ्यते। अत्रैव यदि ईटमपि नैव इयं नाम ऋकं रीकञ्च यदि अत्र योजयामः तर्हि आर्यारीत् इति भवति। अस्तु, ऋकः पक्षे आदौ रूपाणि कथयामः। आरारीत् आरारिष्टाम् आरारिषुः एवं खलु। आरारीः आरारिष्टम् आरारिष्ट आरारिषम् आरारिष्व आरारिष्म एवं खलु। ततः ऋकः रीकश्च पक्षे आर्यारीत् आर्यारिष्टाम् आर्यारिषुः आर्यारीः आर्यारिष्टम् आर्यारिष्ट आर्यारिषम् आर्यारिष्व आर्यारिष्म एवं खलु। इमानि रूपाणि अत्र भवन्ति इति अवधेयम्। लुङि लृङि व्याख्याता कथयति। ऋकः पक्षे आदौ कथयति आररिष्यत् आररिष्यत् आररिष्यताम् आररिष्यन्
आररिष्यः आररिष्यतम् आररिष्यत आररिष्यम् आररिष्याव आररिष्याम ततः लृङि आर्यरिष्यत् इति कथयन्नस्ति क्षन्तव्यः रिङि रीकि च इयङादेशे सति समानानि एव रूपाणि आर्यरिष्यत् आर्यरिष्यताम् आर्यरिष्यन् आर्यरिष्यः आर्यरिष्यतम् आर्यरिष्यत आर्यरिष्यम् आर्यरिष्याव आर्यरिष्याम इति इमानि रूपाणि भवन्ति इति ऋगतौ इति धातुगतः विशेषः कश्चन अत्र सम्पन्नः। अधुना अग्रे पुनः ऋदुपधः धातुः एकः पठ्यमानः वर्तते। अत्र प्रक्रियागताः विशेषाः केचन ऋतुवर्तने इति धातोः अपेक्षया पार्थक्यं भजन्ते। अतः पुनः अत्र ऋदुपधः यद्यपि तदेव यद्यपि ऋतुवर्तने इति ऋदुपधः धातुः पूर्वमेकः पठित एव तथापि अत्र केचन विशेषाः सन्ति उच्यमानाः तान् विशेषान् पठामः। तत्र कथयति मूले किं ग्रहणे ग्रहणार्थकः अयं धातुः उदित् पूर्वं पठितः वर्तते। कथयति ऋदुपदो यं व्याख्याता यं लुकि गृह यं तस्य लुक् यङोचि च द्वित्वे गृह गृह उरदत्वे गर्ह गृह हलादिशेषे गृह अभ्यासस्य ऋग्रीक्रीकः तदाह जर्ग्रहीति इत्यादि मूले जर्गृहीति इति ऋकः ईटश्च पक्षे तदेव कथयन्नस्ति अग्रे व्याख्याता ईट् पक्षे नाभ्यस्तस्याचि पीति सार्वधातुके लघुपदगुणनिषेधः लघुपदगुणो न भवति इति भावः। सम्यक् अग्रे कथयति ईडभावे त्वाः जर्गर्ढि इत्यादि तत्र कथयति जर्गृह ति इति स्थिते लघुपदगुणे जर्गर्ह ति रपरत्वे ढत्वधत्वष्टुत्वढलोपाः एवं खलु नाम तत्र जर्गृह ति इति जायते खलु जर्गर्ह ति इति लघुपदगुणे च सति रपरत्वमादाय एव सः लघुपदगुणः प्रवर्तते। ततः ढत्व अर्थात् होढः धत्व अर्थात् झषस्थोर्धोधः ष्टुत्वं ढलोपः कथं तर्हि स्थितिं प्रक्रियां वदामः जर्गृहति होढः जर्गर्ढति धत्वं जर्गर्ढधि ष्टुत्वं जर्गर्ढढि ढोढलोपः जर्गर्ढि इति ईडभावपक्षे रूपम् अत्र भवति। कथयति यणोमयो द्वे वाच्ये इति शिष्टस्य ढस्य ढत्वविकल्पः अत्र एतेन ढत्वविकल्पः अपि भवितुम् अर्हति। अतः जर्गर्ढि इति अपि रूपम् अत्र भवितुम् अर्हति इति कथयति। एवं खलु बहुवचने तु जर्ग्रहति इति मूले एव तत्र रूपं प्रदत्तं वर्तते। एवं खलु ततः तत्र नैव जर्ग्रहति इति द्विवचने खलु एतावता अस्माभिः जर्गर्ढि इति जर्गृहीति जर्गर्ढि इति प्रथमपुरुषस्य एकवचने रूपं साधितं वर्तते। एवं खलु द्विवचने साधनीयं खलु तत्र जर्गृढः इति दत्तमस्ति तसि ढत्वधत्वादिकं सर्वं जर्गर्ढि इति वदेव ऋकः पक्षे परन्तु एकवचने अस्माभिः ऋकः पक्षे एव रूपं दृष्टम् एतावता
ऋकः रीकश्च पक्षे व्याख्याता कथयन्नस्ति पश्यन्तु। एवं जरिगर्ढि इति ऋकः पक्षे, जरीगर्ढि इति रीकः पक्षे इत्यपि अवधानं कर्तव्यम्। अधुना द्विवचनं प्रति आगन्तव्यं। प्रथमपुरुषस्य द्विवचनं प्रति अधुना आगन्तव्यं। कथयति जरगृढ इति कथयति रुक् ढत्तु धत्तुष्टुत्तु ढलोपाः ङित्वान् नौणः एवं खलु इति रुकः पक्षे। ऋकः पक्षे अपि कथयन्नस्ति व्याख्याता जरिगृढः, रीकः पक्षे जरीगृढः इति च कथयति। ततः जर् एतावता द्विवचनं सम्पन्नम्। अधुना बहुवचने कथयति जर् गृहति इति कथयति अदभ्यस्तात् इति। अतः नाम झि इत्यत्र झस्य अदादेशः इति रुकः पक्षे। रीकः पक्षे जरिगृहति, ऋकः पक्षे जरिगृहति, रीकश्च पक्षे जरीगृहति इति भवति बहुवचने। एतावता प्रथमपुरुषः सम्पन्नः। अधुना मध्यमपुरुषं प्रति आगच्छति। तत्र रुकि ईटि च जरगृहीषि, ऋकि ईटि च जरिगृहीषि, ईटि ऋकि ईटि च जरीगृहीषि। सम्यक् अग्रे कथयति नाभ्यस्तस्याचिति सार्वधातुके इति न लघुपदगुणः। एषु त्रिषु रूपेषु यानि रूपाणि अधुना उक्तानि। इदानीम् ईडभावपक्षे रुकि कथयति जर्घर्क्षि। सम्यक् षडोः कः इत्यादिकं सर्वं द्रष्टव्यम्। ऋकि कथयति जरिघर्क्षि, ईडभावपक्षे एव। पुनः ईडभावपक्षे एव ऋकि जरिघर्क्षि। सम्यक् इति मध्यमपुरुषस्य एकवचनरूपाणि एतावता सम्पन्नानि। षोडश रूपाणि मध्यमपुरुषस्य एकवचनं। द्विवचनं प्रविशति। तत्र तु ईटः विषयो न भवति खलु। अतः जरगृढः थसि परतः रुकि, ऋकि जरिगृढः, ऋकि जरिगृढः, ऋकि जरीगृढः। सम्यक्। ततः तत्र इदानीं एतानि द्विवचनस्य रूपाणि उक्तानि। ततः बहुवचने अपि कथयति। रुकः पक्षे जरगृढः, ऋकः पक्षे जरिगृढः, रीकः पक्षे जरीगृढः। उत्तमपुरुषस्य एकवचने रुकि ऋकि रीकि च ईटः पक्षे कथयति। आदौ किं जर्गृहीमि इति रुकः पक्षे, जरिगृहीमि इति ऋकः पक्षे, जरीगृहीमि इति रीकश्च पक्षे। अपि च यमो वा इत्यनेन ईटः पक्षे इदं सर्वम् अस्ति। इदानीम् ईडभावपक्षे कथयति। तत्र रुकः ईडभावे रुकि जर्गर्मि, ईडभावे ऋकि जरिगर्मि, ईडभावे ऋकि जरीगर्मि इति एकवचने। ततः द्विवचने रुकि जर्गृह्वः, ऋकि जरिगृह्वः, ऋकि जरीगृह्वः इति द्विवचने। बहुवचने कथयति रुकः पक्षे जर्गृह्मः, ऋकि जरिगृह्मः, ऋकि जरीगृह्मः। इमानि रूपाणि भवन्ति। सम्यक्। लिट्टि रुकः पक्षे जर्गर्हाञ्चकार, ऋकः पक्षे जरिगर्हाञ्चकार, रीकश्च पक्षे जरीगर्हाञ्चकार। इमानि रूपाणि उच्यमानानि सन्ति। अस्तु, अत्र वयं भुविलिटि असिलिटि अपि रूपाणि वदिष्यामः। क्रमशः गच्छामः। तत्र आदौ रुकि एव धातुत्रयस्यापि अनुप्रयोगे रूपाणि वदामः। तत्र रुकि क्रीलिटि
जर्गरहाञ्चकार जर्गरहाञ्चक्रतुः जर्गरहाञ्चक्रुः जर्गरहाञ्चकर्थ जर्गरहाञ्चक्रतुः जर्गरहाञ्चक्र जर्गरहाञ्चकार जर्गरहाञ्चकर जर्गरहाञ्चकृव जर्गरहाञ्चकृम भुविलिटि जर्गरहां बभूव जर्गरहां बभूवतुः जर्गरहां बभूवुः जर्गरहां बभूविथ जर्गरहां बभूवत्थुः जर्गरहां बभूव जर्गरहां बभूव जर्गरहां बभूविव जर्गरहां बभूविम असिलिटि जर्गरहामासा जर्गरहामासतुः जर्गरहामासुः जर्गरहामासिथ जर्गरहामासत्थुः जर्गरहामासा जर्गरहामासा जर्गरहामासिव जर्गरहामासिम समीचीनम्। इदानीं ऋगागमपक्षे क्रीलिटि आदौ कथयामः। जरिगरहाञ्चकार जरिगरहाञ्चक्रतुः जरिगरहाञ्चक्रुः जरिगरहाञ्चकर्थ जरिगरहाञ्चक्रतुः जरिगरहाञ्चक्र जरिगरहाञ्चकार जरिगरहाञ्चकर जरिगरहाञ्चकृव जरिगरहाञ्चकृम ततः भुविलिटि जरिगरहां बभूव जरिगरहां बभूवतुः जरिगरहां बभूवुः जरिगरहां बभूविथ जरिगरहां बभूवथुः जरिगरहां बभूव जरिगरहां बभूव जरिगरहां बभूविव जरिगरहां बभूविम असिलिटि जरिगरहामासा जरिगरहामासतुः जरिगरहामासुः जरिगरहामासिथ जरिगरहामासत्थुः जरिगरहामासा जरिगरहामासा जरिगरहामासिव जरिगरहामासिम ततः रीकः पक्षे क्रीलिटि आदौ वदामः। जरीगरहाञ्चकार जरीगरहाञ्चक्रतुः जरीगरहाञ्चक्रुः जरीगरहाञ्चकर्थ जरीगरहाञ्चक्रतुः जरीगरहाञ्चक्र जरीगरहाञ्चकार जरीगरहाञ्चकर जरीगरहाञ्चकृव जरीगरहाञ्चकृम ततः तत्र अग्रे भुविलिटि जरीगरहां बभूव जरीगरहां बभूवतुः जरीगरहां बभूवुः जरीगरहां बभूविथ जरीगरहां बभूवथुः जरीगरहां बभूव जरीगरहां बभूव जरीगरहां बभूविव जरीगरहां बभूविम असिलिटि जरीगरहामासा जरीगरहामासतुः जरीगरहामासुः जरीगरहामासिथ जरीगरहामासथुः जरीगरहामासा जरीगरहामासा जरीगरहामासिव जरीगरहामासिम इमानि रूपाणि भवन्ति। अग्रे लकारः अस्ति लुट् तत्र ऋकः पक्षे कथयति व्याख्याता जर्गरहिता ऋकः च पक्षे कथयति जरिगर्हिता ऋकश्च पक्षे कथयति जरीगर्हिता क्रमशः रूपाणि वदामः। अतो ऋकः पक्षे कथयामः। जर्गर्हिता जर्गर्हितारौ जर्गर्हितारः जर्गर्हितासि जर्गर्हितास्थः जर्गर्हितास्थ जर्गर्हितास्मिन् जर्गर्हितास्वः जर्गर्हितास्मः। ऋकः पक्षे जरिगर्हिता जरिगर्हितारौ जरिगर्हितारः जरिगर्हितासि जरिगर्हितास्थः जरिगर्हितास्थ जरिगर्हितास्मिन् जरिगर्हितास्वः जरिगर्हितास्मः। रीकः च पक्षे जरीगर्हिता जरीगर्हितारौ जरीगर्हितारः जरीगर्हितासि जरीगर्हितास्थः जरीगर्हितास्थ जरीगर्हितास्मिन् जरीगर्हितास्वः जरीगर्हितास्मः। लृटि ऋकः पक्षे कथयति व्याख्याता जर्गर्हिष्यति वदामः सर्वाणि रूपाणि जर्गर्हिष्यति जर्गर्हिष्यति जर्गर्हिष्यतः जर्गर्हिष्यन्ति जर्गर्हिष्यसि जर्गर्हिष्यथः जर्गर्हिष्यथ जर्गर्हिष्यामि जर्गर्हिष्यावः जर्गर्हिष्यामः। ऋकः पक्षे जरिगर्हिष्यति जरिगर्हिष्यतः जरिगर्हिष्यन्ति जरिगर्हिष्यसि जरिगर्हिष्यथः जरिगर्हिष्यथ जरिगर्हिष्यामि जरिगर्हिष्यावः जरिगर्हिष्यामः। ऋकः पक्षे कथयति अग्रे व्याख्याता जरीगर्हिष्यति जरीगर्हिष्यतः जरीगर्हिष्यन्ति जरीगर्हिष्यसि जरीगर्हिष्यथः जरीगर्हिष्यथ जरीगर्हिष्यामि जरीगर्हिष्यावः जरीगर्हिष्यामः। समीचीनम्। अधुना लोटि
रूपाणि उच्यमानानि सन्ति तानि पश्यामः। तत्र ऋकः पक्षे कथयति जर्गृहीतु। ऋकः ईटश्च पक्षे, ईडागमः अत्रापि भवत्येव खलु। ततः ऋकि ईटि जरिगृहीतु। सम्यक्। रीकि ईटि जरी गृहीतु। अधुना ऋकि ईडभावे जर्गर्ढु, ऋकि ईडभावे जरिगर्ढु, रीकि ईडभावे जरीगर्ढु। अधुना ऋकि तातङि जर्गृढात्, ऋकि तातङि जरिगृढात्, रीकि तातङि जरीगृढात् इति इमानि रूपाणि व्याख्यात्रा उक्तानि प्रथमपुरुषस्य एकवचने। द्विवचने ऋकि कथयति, प्रथमपुरुषस्य द्विवचने जर्गृढां, ऋकि कथयति जरिगृढां, रीकि कथयति जरीगृढां। बहुवचने ऋकि कथयति जरगृहतु, ऋकि कथयति जरिगृहतु, रीकि कथयति जरीगृहतु। मध्यमपुरुषे ऋकि कथयति जरगृढि, ऋकि कथयति जरिगृढि। तदनन्तरं रीकि जरीगृढि। उत्तमपुरुषे ऋकि कथयति जरगृहाणि, ऋकि कथयति जरिगृहाणि, रीकि कथयति जरीगृहाणि। इमानि नाम सर्वोऽपि लोट्लकारः स्वयमेव उक्तः व्याख्यात्र। अग्रे लङि कथयति, मूले वयं क्व स्मः, मूले तु लटः रूपाणि प्रदाय ततः प्रायः अग्रे तत्र लुङः लङः रूपं प्रदत्तं वर्तते। किम् अजर्घर्ट् इति। सम्यक् पश्यामः, इदं रूपं व्याख्यात्रापि अग्रे उच्येत एव। व्याख्याता कथयति लङि अजर्गृहीत् इति ऋकि ईटि। सम्यक्। अग्रे ऋकि ऋकि ईटि च कथयति, प्रथमपुरुषस्य एकवचने एव अजरिगृहीत्। इदानीं रीकि ईटि च अजरीगृहीत्। ईडभावे तु तदेव अधुना कथयन् अस्ति, यद् मूले रूपं दत्तमस्ति अजर्घर्ट्, तत्र कथयति ईडभावे तु अजर्गर्हत् इति स्थिते हल्ङ्यादिना तलोपे का स्थितिः जाता अजर्गर्ह्, हस्य ढत्वे अजर्गर्ह्ड्, अजर्गर्ह्ड् अजर्गर्ढ्, गस्य भष् घकारः अजर्घर्ढ्। तदनन्तरं वावसाने इति भवति खलु, विकल्पेन चर्त्वे सति जष्टुं चर्तुम्। अतः अजर्घर्ड् अजर्घर्ट्, जष्टुपक्षीयं न दत्तमत्र, चर्तुपक्षीयमेव दृश्यते। अस्तु, तर्हि ऋकि ईडभावे अजर्घर्ट्, ऋकि ईडभावे च अग्रे कथयति अजरिघर्ट्, रीकि ईडभावे च कथयति अजरीघर्ट्। सम्यक्। इति प्रथमपुरुषस्य एकवचनस्य इमानि रूपाणि। अग्रे कथयति एकाच् ग्रहणे सत्यपि यङ्लुकि भष्, एकाचो भषो भश्च शन्तस्य ध्वोः इत्युच्यते। गुणो यङ्लुकोः इत्यनेन ष्टिपा शपा इति निषेधस्य अनित्यत्वज्ञापनादित्याहुः इति पूर्वमस्माभिः विचारः पठितः वर्तते। अतः भष्भावः भवत्येव, अतः एकाचग्रहणेन भष्भावः अत्र न इति न वक्तव्यं। तस्य अनित्यत्वं, नित्यानित्यत्वम् उच्यते अपेक्षितानाम् इष्टानां रूपाणां साधनाय। द्विवचने ऋकः पक्षे कथयति व्याख्याता अजर्गृढां, ऋकः पक्षे अपि कथनीयं खलु, तत्र अजरिगृढां, ऋकः पक्षे अजरीगृढाम् इति रूपाणि। बहुवचने कथयति
तत्र त्रयस्य चिह्नम् अस्ति खलु अग्रे, नाम त्रीणि रूपाणि अत्र अवगच्छन्तु। नाम मया तु रुकः पक्षे एव उक्तानि, परन्तु रिकः रीकश्चापि पक्षे अत्र त्रीणि रूपाणि अवगच्छन्तु इति व्याख्यातुः तृतीया सङ्ख्या नाम त्रीणि इति यल्लिखितं वर्तते तत्र अयमभिप्रायः। एवमेव बहुवचने अपि रुकः एकं रूपं दत्तमस्ति अधुना, लाघवेन वदनस्ति इति अभिप्रायः। तत्र अजरगृहुः इति रुकः पक्षे, रिकः पक्षे, अजरीगृहुः रीकश्च पक्षे, अजरीगृहुः इति गुणस्थं भवति सार्वधातुकम् इत्यनेन ङीति च इत्यस्य च प्रवृत्त्या, ङीति च इति निषेधस्य च प्रवृत्त्या मध्यमपुरुषं प्रति आगच्छति अधुना। तत्रापि ईटः पक्षे रुकि कथयति, अजरगृहीः, रिकः पक्षे रिकि ईटि, अजरिगृहीः तत् स्वयमेव ज्ञातव्यम्, अग्रिममपि स्वयमेव ज्ञातव्यं। रुकः ईटश्च पक्षे, रिकः ईटश्च पक्षे, रीकः ईटश्च पक्षे, अजरीगृहीः, सम्यक् इति रूपं भवति। इदानीम् ईडभावपक्षे त्रीणि रूपाणि, तत्र रुकि आदौ अजर्घर्ट्, रिकि अजरिघर्ट् पूर्वदेव, रीकि अजरीघर्ट्, इमानि रूपाणि भवन्ति। समीचीनं। ततः इति प्रथमपुरुषस्य एकवचने तावता रूपाणि सिद्धानि, मध्यमपुरुषस्य एकवचने। इदानीं द्विवचने कथयति, अजर्गृढम् इति रुकः पक्षे, रिकः पक्षे अस्माभिः स्वयं वक्तव्यम् अजरीगृढम्, एवं रीकः पक्षे अपि वक्तव्यम् अजरीगृढम्। बहुवचने रुकः पक्षे एकं रूपं कथयति अजर्गृढ, द्वितीयं रूपम् अजरीगृढ रिकः पक्षे, तृतीयं रीकः पक्षे अजरीगृढ। इदानीम् उत्तमपुरुषं प्रति आगच्छति, तत्रापि त्रीणि रूपाणि। तत्र रुकः पक्षे अजर्गृहम् एवं खलु, रिकः पक्षे अजरीगृहम्, रीकः पक्षे अजरीगृहम् इति त्रीणि रूपाणि। उत्तमपुरुषस्य द्विवचने रुकः पक्षे अजर्गृह्व, रिकः पक्षे अजरिगृह्व, रीकः पक्षे अजरीगृह्व, इमानि रूपाणि भवन्ति। अग्रे उत्तमपुरुषस्य बहुवचने रुकः पक्षे अजर्गृह्म, रिकः पक्षे अजरिगृह्म, रीकः पक्षे अजरीगृह्म, इमानि रूपाणि भवन्ति। सम्यक्। विधिलिङ्गि तु तत्र जर्गृह्यात् त्रीणि रूपाणि, नाम विधिलिङ्गि तत्र प्रथमपुरुषस्य एकवचने रूपाणि समानानि एव, सम्यक्। परन्तु तत्रापि रुकः पक्षे, रिकः पक्षे, रीकश्च पक्षे रूपाणि भविष्यन्ति। द्विवचनादौ तु भेदः भविष्यति एव यासुटः कारणात्। सर्वाणि रूपाणि वदामः। आदौ विधिलिङ्गि रुकः पक्षे कथयामः। तत्र जर्गृह्यात्, जर्गृह्यातां, जर्गृह्युः, जर्गृह्याः, जर्गृह्यातं, जर्गृह्याता, जर्गृह्यां, जर्गृह्याव, जर्गृह्याम, इमानि रुकः पक्षे। अग्रे रिकः पक्षे कथयामः, जरीगृह्यात्, जरीगृह्यातां, जरीगृह्युः, जरीगृह्याः, जरीगृह्यातं, जरीगृह्याता, जरीगृह्यां, जरीगृह्याव, जरीगृह्याम। सम्यक्। अधुना रीकः पक्षे जरीगृह्यात्, जरीगृह्यातां, जरीगृह्युः, जरीगृह्याः, जरीगृह्यातं, जरीगृह्याता, जरीगृह्यां, जरीगृह्याव, जरीगृह्याम। सम्यक्। अधुना आशीर्लिङ्गि रुकः पक्षे आदौ कथयामः, जर्गृह्यात्, जर्गृह्यास्तां, जर्गृह्यासुः, जर्गृह्याः, जर्गृह्यास्तं, जर्गृह्यास्ता, जर्गृह्यासं, जर्गृह्यास्व, जर्गृह्यास्म। रिकः पक्षे
जरिगृह्यास्तां जरिगृह्यासुः जरिगृह्याः जरिगृह्यास्तं जरिगृह्यास्त जरिगृह्यासं जरिगृह्यास्व जरिगृह्यास्म रीकः पक्षे जरीगृह्यास्तां जरीगृह्यासुः जरीगृह्याः जरीगृह्यास्तं जरीगृह्यास्त जरीगृह्यासं जरीगृह्यास्व जरीगृह्यास्म इमानि रूपाणि भवन्ति. सम्यक्. लुङि कथयति अस्ति जो वृत्ते इति नित्यमीट् अजर्गर्हीत् नाम रूपत्रैविध्यं भविष्यति इति भावः. तत्र रुकः पक्षे एव एतद् रूपम् अस्ति. तर्हि रूपाणि वदामः. अजर्गर्हीत् अजर्गर्हिष्टाम् अजर्गर्हिषुः अजर्गर्हीः अजर्गर्हिष्टम् अजर्गर्हिष्टा अजर्गर्हिषम् अजर्गर्हिष्व अजर्गर्हिष्म. ऋकः पक्षे अजरिगर्हीत् अजरिगर्हिष्टाम् अजरिगर्हिषुः अजरिगर्हीः अजरिगर्हिष्टम् अजरिगर्हिष्ट. उत्तमपुरुषे अजरिगर्हिषम् अजरिगर्हिष्व अजरिगर्हिष्म. सम्यक्. इदानीं रीकः पक्षे अपि वदामः. अजरीगर्हीत् अजरीगर्हिष्टाम् अजरीगर्हिषुः अजरीगर्हीः अजरीगर्हिष्टम् अजरीगर्हिष्ट अजरीगर्हिषम् अजरीगर्हिष्व अजरीगर्हिष्म. इमानि रूपाणि भवन्ति. अग्रे लृङि रुकः पक्षे अजर्गर्हिष्यत् अजर्गर्हिष्यताम् अजर्गर्हिष्यन् अजर्गर्हिष्यः अजर्गर्हिष्यतम् अजर्गर्हिष्यत अजर्गर्हिष्यम् अजर्गर्हिष्याव अजर्गर्हिष्याम. ऋकः पक्षे अजरिगर्हिष्यत् अजरिगर्हिष्यताम् अजरिगर्हिष्यन् अजरिगर्हिष्यः अजरिगर्हिष्यतम् अजरिगर्हिष्यत अजरिगर्हिष्यम् अजरिगर्हिष्याव अजरिगर्हिष्याम. इदानीं रीकः पक्षे वदामः. अजरीगर्हिष्यत् अजरीगर्हिष्यताम् अजरीगर्हिष्यन् अजरीगर्हिष्यः अजरीगर्हिष्यतम् अजरीगर्हिष्यत अजरीगर्हिष्यम् अजरीगर्हिष्याव अजरीगर्हिष्याम. इति इमानि रूपाणि भवन्ति. सम्यक्. एतावत् पर्यन्तं गृहू इति धातोः विशेषसम्पन्नः अस्य रूपाणि सम्पन्नानि. तत्र तत्र अपेक्षितस्थले प्रक्रियागताः विशेषाः अपि दृष्टाः. अन्यथा प्रक्रिया सर्वापि एतावता दशगण्यां पठिता एव वर्तते. अत्र तु आधिक्येन स्मरणमेव वर्तते. ऋग् ऋगादयः अत्र नूतनाः विषयाः भवन्ति तावदेव. तेषां कारणादेव अत्र रूपभेदोऽपि भवति. इदानीं श्नाविकरणस्य ग्रह उपादाने इति धातोः विषये उच्यमानं वर्तते. व्याख्याता मूलं प्रति इङ्गितं करोति. गृह्णाते स्त्विति मूले उक्तं गृह्णातेस्तु जागृहीति जाग्राढी एवं रूपेषु भेदः कश्चन भवति इति उच्यते. किं कथयति? ग्रह उपादाने उपदाने इति जातमस्ति मम पुस्तके. तत् परिष्कुर्वन्तु. भवतां पुस्तके यदि सम्यक् अस्ति तर्हि तु क्लेशो नास्ति. ग्रह उपादाने इत्यस्मादित्यर्थः. कथयति? अदुपधोऽयम् अयं धातुः अदुपधः वर्तते, ऋदुपधः नास्ति. सम्यक् इत्युच्यते. कथयति? ईटि आह जाग्रहीति नाम लटि प्रथमपुरुषस्य एकवचने तत्रापि ईटः पक्षे इदं रूपम् उच्यमानं वर्तते इति भावः. सम्यक्. तत्र जाग्रहीति इति खलु. कथयति? इति यङो लुकालुप्तत्वात् तिपः पित्वात् ग्रहीज्या वैवधिः इति सम्प्रसारणम् इति भावः. एवं खलु. अतः कथं प्रक्रिया? गृह यङ् लुक् गृह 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 एवं खलु. कुहोश्चुः जगृह दीर्घोकितः जागृह जागृह इति जायते. तिपि ईटि जागृहीति इति सिद्ध्यति. अग्रे व्याख्यातः ईडभावे त्वाः जाग्राढी इति.
अदुपदः अस्ति, अयं मृदुपदः नास्ति, अतः अत्र ऋकः ऋकः रीकः वा प्रसङ्गः नास्ति। एवं खलु? अस्तु, ईडभावे यद्रूपम् अस्ति ततः आरभ्य जाग्राढि इत्यतः आरभ्य वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनं पाठः तावत् अत्रैव उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते यङ्लुक् प्रकरणस्यास्य अस्माकं क्रमे अयं नवमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।